ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यन्तु देवगणाः सर्वे पूजामदाय मामकीम्
ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु
इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च।
पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय
पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं
पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम्
इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च।
पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मां किम्
पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं
यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः
कामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय च। ॐ यान्तु देवगणाः सर्वे पूजामदाय मामकीम् इष्टकामसमृद्धयर्थं पुनरपि पुनरागमनाय
यान्तु देवगणाः सर्वे पूजामदं